नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः अर्जुनविषादयोगमिति प्रथम अध्यायात् समुद्धृतः अन्तिमः श्लोकः 47 श्लोकः अहमत्र पठामि। एवमुक्त्वार्जुनः संख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः। अतः श्लोकस्य पदच्छेदः। एवम् उक्त्वा अर्जुनः संख्ये रथोपस्थे उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः। अतः श्लोकस्य अस्य अन्वयः। संख्ये एवम् उक्त्वा शोकसंविघ्नमानसः अर्जुनः सशरं चापं विसृज्य रथोपस्थे उपाविशत्। अत्र सारांशः सञ्जयः धृतराष्ट्रं प्रति इत्थं ब्रवीति। हे राजन्, युद्धभूमौ इत्थम् उक्त्वा अर्जुनः शोकेन अत्यन्तं चञ्चलमनस्कः भूत्वा स्वस्य शरयुक्तं गाण्डीवम् उपेक्ष्य रथोपस्थे विवशः सन् उपाविशत् इत्येव श्लोकस्य अस्य सारांशः। अर्जुनविषादयोगमिति प्रथम अध्यायस्य अन्तिमः श्लोकः भवति एषः। धन्यवादः।